ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यां च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् स्वाहा ॐ आकृष्णेन रजसा वर्तमानो